आदिदेव आदिदेवनमस्तुभ्यम् प्रसीद मम भास्करा दिवाकर नमस्तुभ्यम् प्रभाकर नमोऽस्तु ते सप्ताश्वरधमारूढम् प्रचण्डम् कस्य पात्मजन् श्वेतपद्मधरम् देवम् त्वं सूर्यम् प्रणमाम्यहम् लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् त्रैगुण्यं च महासूरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवम् तम् सूर्यम् प्रणमाम्यहम् बृंहितम् तेजसां पुञ्जम् वायुराकाशमेव च प्रभुस्त्वम् सर्वलोकानां तं सूर्यम् प्रणमाम्यहम् बन्धूकपुष्पसङ्काशम् हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं लोककर्तारं महातेजः प्रदीपनम् महापापहरं देवं तं सूर्यं प्रणमाम्यहम् श्रीविष्णुं जगतां नाथम् ज्ञान विज्ञान मोक्षदम् महापापहरम् देवम् त्वम् सूर्यम् प्रणमाम्यहम् सूर्याष्टकम् पठेन् नित्यम् अपुत्रो लभते पुत्रम् दरिद्रो धनवान् भवेत् अमिषम् मधुपानम् च यः करोति रवेधिने सप्त जन्म भवे जन्म जन्म दरिद्रता स्त्री तैलमधुमांसानिये त्यजन्ति रवेर्धिने न व्याधिशोक दारिद्र्यम् सूर्यलोकम् स गच्छति ततो युद्धपरिश्रान्तम् समरे चिन्तयास्ति तम् रावणम् चाग्रतो दृष्ट्वा युधाय समुपस्थितम् दैवतैच्छ द्रष्टुमभ्यागतोरणम् उप आगम्य 브వీ드్రామమకోస్యో భగవాన్ ఋషిః అగస్త్యువాచ్య రామ రామ మహాబాహు శృణుదుహ్్యం సనాతనమ్ ఏన సర్వానయీన్ వత్స సమరే విజయిష్యసి ఆదిత్య హృదయం పుణ్యం सर्वशत्रुविनाशनम् जयावहं जपे नित्यमक्षयम् परमं शिवम् सर्वमङ्गलमाङ्गल्यम् सर्वपापप्रणाशनम् चित्ताशोकप्रशमनम् आयुर्वध्वनमुत्तमम् रसिमन्तम् समुद्यन्तम् देवासुरमस्मृतम् पूजयस्व विवस्वन्तम् भास्करम् भुवनेश्वरम् सर्वदेवात्मको ह्येष भावनः देवासुरगणान् लोकान् पातिगभस्तिभिः केष ब्राह्म च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो दनदः यमः सोमो ह्यापाम् पतिः पितरो वसवः साध्या मरुतो मनुः वायुर्वह्निः प्रजाप्राणः ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषागवस्ति मान् सुवर्णसदृशो भानुर्विस्वरेत दिवाकरः हरिद सहस्रार्चितिः सप्त सप्तर्मिरीचि मान् सिमिरोन्मदनः शम्भुस्पस्थ माताण्डं सुमान् हिण्य गर्भ शिशिस्तपनो भास्कर रवि अग्निगर्भदिदे पुत्र शंक शिशिनाशन व्योमनात स्तमो भेदी ऋग्यजुहुस्मवारग घन मित्रो विन््यवी प्लब आतपी मंडली मत पिंगल सर्वतापन विर्विश्वो महातेजः रक्तः सर्व भवोद्भवः नक्षत्र विश्वभावनः तेजसामपि तेजस्वी द्वादशात्म नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमाय नमः ज्योतिर्कणानाम् पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम भुग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्य भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय पतये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिन्निघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतम् तदेव सृजति प्रभुः आयत्येष तपत्येष वर्षत्येषिभिः येष सुप्तेषु जागतिभूतेषु परिनिष्ठितः एषश्चैवाग्निहोत्रम् च फलम् चैवाग्निहोत्रिणाम् वेदाच्य कृतवत्यैव क्रतूनाम् फलमेव चा यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः फलश्रुती येनमापत्सु कृत्येषु कान्तारेषु बहेषु च कीर्तयन् पुरुषः कच्चिनावसीदती राघव पूजयस्वै नेकाग्रो देवदेवम् जगत्पतिम् एतत् त्रिगुणितम् जत्वा युद्धेषु विजयिप्यसी अस्मिन् क्षणे महाबाहो रावणम् त्वम् अधिप्यसि एवमुक्त्वाम् तथा गस्त्यो यथागतम् एतत् श्रुत्वा महातेज नष्टसोको भवत्तदा धारयान् मास सुप्रितो राघव आदित्यम् प्रेक्ष्य जत्वा तु परम् हर्षमवाप्तवान् त्रिराच्य शुचिर्भूत्वा धनुराधाय वीर्यवा रावणम् प्रेक्ष्य पृष्ट्वात्मा युद्धाय समुपागमत् सर्वयत्वेन महतावदे वदेत् तस्य धृतो भवत् अधरविरवधम् निरीक्ष्य रामम् मुदितमनाः परमम् प्रहुष्यमाणः निशि संशयम् विदित्वा सुरगणमध्यगतो वचस्त्वरेति इति श्रीवाल्मीकिरामायणान्तार्भत आदित्यहृदयस्तोत्रम्